श्रीसूक्तम्। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवहां तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपर्पये क्षीर्माधेवीर्दुषतां कांसोऽस्मितां हिरण्यप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्नेनश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षो च बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उभयतु मां देवसखकीर्तिश्च मणिनाशः प्रादद्भूतोऽद्विराट्रेऽस्मिन् कीर्तिमिद्धिं दधातु मे सुक्ष्पिपाशामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अमोदिमदविद्भञ्ज सर्वान् निर्नुत मे गृहात् खन्दध्वारा दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीहुं सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममामोदिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यश्च मयि श्रीश्रयतां यशः कर्दमेन प्रजा पूता मयि सम्भव कर्दमा श्रियं वाशय मे कुले मातरं पद्ममालिनीम् आपश्रुतन्तु श्रिद्धानि चिक्ली सवस मे गृहे निजदेवीं मातरग्श्रियं वाशय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्धेयं पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।